यदुक्तम् अविद्यानिवृत्तिरेव मोक्षः सा च ब्रह्मविज्ञानादेव भवति इति तदभ्युपगम्यते। अविद्यानिवृत्तिरेव मोक्षः इति अद्वैतिना उक्तं तत् अस्माभिः अङ्गीक्रियते। विद्या नाम अस्माकं सिद्धान्ते कर्म पुण्यपापात्मकं तदेव कर्म अविद्या इत्युच्यते। सर्वकर्मक्षयः मोक्षः इति अस्माकं मतेपि इष्टमेव। अविद्या कर्मसंज्ञान्या तृतीया शक्तिरिष्यते इति। अस्माकं सिद्धान्ते प्रतिबन्धनिवृत्तिरेव मोक्षः इति स्वीक्रियते। जीवस्य स्वाभाविकं यत् स्वरूपमस्ति तत् कर्मणा तिरोहितमस्ति। कर्मणः निःशेषस्य क्षयः यदि भवति तर्हि स्वाभाविकस्य स्वरूपस्य आविर्भावः भवति। मणिः अस्ति, मणेः प्रभा तावत् तत्र मलवशात् विस्तृता नास्ति। मणेः प्रक्षालनं यदि क्रियते तर्हि प्रभा तावत् वितता भवति। इयं प्रभा नूतनतया नोत्पन्ना, मणेरेव इयं प्रभा प्रतिबन्धनिवृत्तिः कृता। तद्वत् प्रतिबन्धनिवृत्तिरेव मोक्षः। निसङ्कोचप्रणाशः इति तत्र अधीनसारावल्याम् उक्तम्। अतः अविद्यानिवृत्तिर्मोक्षः इति चेत् अविद्याशब्दस्य कर्म इति अर्थः यदि स्वीक्रियते तर्हि कर्मनिवृत्तिः मोक्षः अस्माकं मतेपि इष्यते। अथवा अविद्याशब्दस्य अज्ञानमित्यर्थः स्वीक्रियते चेदपि अस्माकं हानिर्नास्ति। मोक्षदशायां सर्वज्ञत्वं भवति, तावत् ततः प्राक् किं भवति, सर्वज्ञत्व अभावः भवति, अविद्या वर्तते। तस्याः अविद्यायाः निवृत्तिः भवत्येव। एवञ्च अविद्यानिवृत्तिर्मोक्षः इति पक्षः अस्माकम् इष्ट एव। यदि भावस्वरूपः एव मोक्षः वक्तव्यः इति स्वीक्रियते तदानीमपि दोषः नास्ति। अविद्यानिवृत्तिः ब्रह्मस्वरूपप्राप्तिरेव। भावान्तरम् अभावः इति अस्माकं पक्षः। अभावो नाम अन्यो भावः। घटध्वंसो नाम घटापेक्षया अन्यो यः भावः कपालस्वरूपः स एव। भावान्तरम् अभावो हि कयाचित्तु यपेक्षया। कयाचित् केनचित् आकारेण भावः एव अभावः इत्युच्यते। एवञ्च अविद्यानिवृत्तिर्मोक्षः इत्युच्यते चेदपि तत् ब्रह्मस्वरूपप्राप्तौ पर्यवस्यते। परन्तु अविद्यानिवृत्त्यर्थं भवद्भिः उक्तं किम् उक्तम्? तत्र वाक्यार्थज्ञानमपेक्षितम्। तत्र वेदान्तवाक्यैः विधिस्थितं ज्ञानं किं रूपमिति विवेचनीयम्। अत्र किञ्चित् स्वारस्यम्। वेदान्तवाक्यैः ब्रह्मविदाप्नोति परम् इत्यादिभिः विधातुम् इष्टं किञ्चित् ज्ञानमस्ति। तत् किं रूपम् इति विवेचनीयम् इति वदति। अत्र किं रूपत्वं नाम किम्? अस्माकं मतेपि मया उक्तं पूर्वमेव ज्ञानादेव मोक्षः। परन्तु इदं ज्ञानम् उपासनाप्रदं। तत् नित्यनैमित्तिक कर्माङ्गकम् इति अस्माभिरुक्तम्। भवद्भिस्तु किमुक्तं? कर्माङ्गकं ज्ञानं न, कर्मणः अङ्गत्वं नास्ति, कर्मणां विदिशायामेव पर्यवसानम् इति भवद्भिरुक्तम्। तर्हि किं रूपं? किं कर्माङ्गकं
कृतकर्माङ्गतभिन्नम् इति विवेचनीयम् इति अर्थः। अत्र कश्चित् विचारणीयः अंशः विधित्सितम् इत्युक्ते ज्ञानस्य विधेयत्वं कथम्? अस्माभिः बहुवारम् उच्यते ज्ञानम् इच्छा च विधातुं न शक्यते। भगवता विधित्सितम् इति अनुवादः कृतः इत्युक्ते विधित्सितम् इत्यस्य अज्ञाततया ज्ञापयितुम् इष्टम् इत्येव अर्थः। कर्तव्यतया उपदिष्टम् इति नार्थः। कीदृशं ज्ञानं मोक्षसाधनम् इति ज्ञापयितुम् इष्टम् ज्ञायते वा? तत्र विचारः परमते वाक्याद् वाक्यार्थज्ञानं मात्रपदेन वाक्यात् परम्परया जायमानं ज्ञानं विदस्यते। वाक्यात् वाक्यार्थज्ञानमात्रं न वाक्यादेव वाक्यार्थज्ञानं वाक्याधीनं यद् वाक्यार्थज्ञानं तदेव मोक्षसाधनम् इत्युच्यते। एवकारेण किं व्यावर्त्यते? तन्मूलकं यत् उपासनात्मकं ज्ञानं तद्व्यावर्त्यते। वयमपि वेदान्तवाक्येन उत्पन्नं यत् उपासनात्मकज्ञानं तदेव मोक्षसाधनम् इति ब्रूमः। उत तन्मूलकम् उपासनात्मकं ज्ञानम् इति न तावत् वाक्यजन्यं ज्ञानं तस्य विधानमन्तरेणापि वाक्यादेव सिद्धे। वाक्यात् साक्षाज्जन्यं यत् ज्ञानं तत् विधातुं न शक्यते। तत् विधानमन्तरेणापि वाक्यादेव सिद्धे। तर्हि किम् आयाति? तर्हि विधित्सितं ज्ञानम् इत्यस्ति किल? इदानीं विधित्सितं ज्ञानम् इत्यत्र विचारः पुनः कर्तव्यः। अज्ञातं यत् ज्ञापयितुम् इष्टं तद् विधित्सितम् इति अर्थवर्णनम् अस्माभिः क्रियते। परन्तु विकल्पे एकः वाक्यात् साक्षात् जायमानं ज्ञानं। वाक्यात् साक्षात् जायमानं ज्ञानम् इति एकः कल्पः अस्ति किल? तस्मिन् पक्षे विधातुं योग्यत्वम् अज्ञाततया ज्ञापयितुम् इष्टत्वम् इति उच्यते। अज्ञातं यद् ज्ञापयितुम् इष्टम् इत्युच्यते तर्हि तस्य विधानमन्तरेणापि वाक्यादेव सिद्धे इति उत्तरग्रन्थः अननुकूलः। उत्तरग्रन्थदर्शनेन विधेयत्वं लभ्यते किल? नाम विधेयत्वं नाम कर्तव्यतया बोध्यत्वं लभ्यते किल? तस्य विधानमन्तरेणापि वाक्यादेव सिद्धेः इति ग्रन्थेन कर्तव्यतया विधेयत्वमेव इष्टमिति तस्य खण्डनं क्रियते। कर्तव्यतया विधेयत्वं वाक्यात् जायमानस्य वाक्यार्थज्ञानस्य नास्ति इति खण्डनेन किं ज्ञायते? विधित्सितम् इति ग्रन्थस्य कर्तव्यतया ज्ञापनीयमेव अर्थः इति ज्ञायते। प्रश्नः ज्ञायते किल? तर्हि किं वक्तव्यम् इति चेत् वेदान्तवाक्यैः विधित्सितम् इति तु भगवता स्वमतानुसारेण उक्तम्। अद्वैतिनः अविधेयज्ञानमिति वदन्ति। इदं ज्ञानं विधेयमिति ते न वदन्ति। स्वमतरीत्या तैः उक्तम्। भगवता स्वमते तु विधेयत्वं स्वीकृतमस्ति।
स्वमतरीत्या कथं परमतखण्डनं कर्तुं शक्यते इति चेत् अयमभिप्रायः स्वमते तावत् कर्तव्यतया विधेयत्वमस्ति परमतेपि तादृशविधेयत्वं वक्तव्यं यतः श्रुतौ विद्यात् उपासीत विजानीयात् इत्यादि प्रयोगः बहुत्र दृश्यते तदनुसारेण विधिस्थितम् इति यथाश्रद्धया उक्तम् तत्र भवता नेष्यते चेदपि ज्ञानस्य विधेयत्वं मयापि नेष्यते भवद्भिः यादृशं ज्ञानम् उच्यते तादृशं ज्ञानं विधेयं न इति अस्माभिरपि स्वीक्रियते परन्तु ज्ञानस्य विधेयत्वं श्रुतौ सम्पन्नं वर्तते अतः तत् सिद्धवत्कृत्य विधिस्थितम् इत्युक्तम् तस्य विधानमन्तरेणापि वाक्यादेव सिद्धेः एतादृशं श्रुतिस्तु विदधाति परन्तु विधेयत्वं भवदुक्ते उपाये नास्ति तावन्मात्रेण अविद्या निवृत्ति अनुपलब्धेश्च तत्र वदति श्रुतिः न विदधाति सा अनुपलब्धिः अज्ञातं ज्ञापयतु अस्माभिः न ज्ञातं वाक्यार्थज्ञानमात्रेण अविद्यानिवृत्तिर्भवति इति न ज्ञातं श्रुतिः वाक्यार्थज्ञानमात्रेण अविद्यानिवृत्तिर्भवति इति ज्ञापयति इति चेत् तत्र वदति तावन्मात्रेण केवलं वाक्यार्थज्ञानेन अविद्यानिवृत्तिस्तु लोके न दृष्टा भगवता आपस्तम्भेन वाक्यार्थज्ञानमात्रस्य मोक्षसाधनत्वं निरस्तम् इदं वाक्यं सौन्दर्याधिकरणे तत्र कथितं वर्तते उपात्तं वर्तते भगवता बुद्धेः क्षेमप्रापणं तत् शास्त्रैः प्रतिष्ठितं बुद्धेः चेत् क्षेमप्रापणं इहैव न दुःखमुपलभेत बुद्धेः ज्ञाते क्षेमप्रापणं मोक्षश्चेत् तत् शास्त्रविरुद्धं बुद्धे चेत् क्षेमप्रापणं बुद्धे एव यदि नाम शाब्दबोधे जाते एव यदि मुक्तिः इदानीम् अत्रैव मोक्षः भवेत् सौन्दर्याधिकरणे भाषितं सेयं जीवन्मुक्तिः भगवता आपस्तम्भेनापि तत्र निरस्ता इति पङ्क्तिः वर्तते तत्र जीवन्मुक्तिखण्डने इदं वाक्यं वर्तते तत्र वदति सत्यं वाक्यज्ञानं वाक्यात् वाक्यार्थज्ञानं भवति तत्र एवं वदामः भेदवासना यावत्पर्यन्तं न गच्छति तावत्पर्यन्तं वाक्यं ज्ञानमेव न जनयति भेदवासनायाः अनादिकाल उपचितायाः ध्यानेनैव निवृत्तिर्भवति इति ह्यः उक्तम् यावत्पर्यन्तं ध्यानेन भेदवासनायाः निरासः न भवति तावत्पर्यन्तं इदं वाक्यं तत्त्वमस्यादिवाक्यं अविद्यानिवर्तकं शाब्दबोधमेव न जनयति शाब्दबोधः इति शब्दः तैः नोच्यते वाक्यार्थज्ञानं न जनयति इति तर्हि पश्यतु वाक्यस्य वाक्यार्थज्ञानजनकत्वे ध्यानपर्यन्तं सहकारी अपेक्षितम् ध्यानपर्यन्तसहकारिणा भेदवासना निरस्ता चेत् तदनन्तरं जायमानं वाक्यार्थज्ञानम् अविद्यां निवर्तयति का अनुपत्तिः आपस्तम्भखण्डनम् इदानीं न लगति न तथा कथं वक्तुं शक्यते शब्दश्रवणमात्रेण वाक्यार्थज्ञानं सर्वेषां भवत्येव
शब्दश्रवणमात्रेण वाक्यार्थज्ञानं सर्वेषां भवत्येव। तर्हि शब्दश्रवणमात्रेण वाक्यार्थज्ञानं सर्वेषां भवति चेत् वाक्यार्थज्ञानं न भवति कथं वक्तुं शक्यते? तावत्पर्यन्तं प्रतीक्षा कथं कुर्यात्? शाब्दबोधस्य कृते कानिचित् कारणानि अपेक्षितानि, तानि सन्ति शाब्दबोधः भवति। कस्मिन् समाजे मनननिधिध्यासनैव प्रवेशः नास्ति इति चेत् जातेपि सहसा अनिवृत्तिः न दोषाय, भेदज्ञान अनिवृत्तिः न दोषाय। अस्तु जातमिति वयं स्वीकुर्मः, वाक्यार्थज्ञानं जातम्, इहैव न दुःख उपलभेत इत्युक्तं किल? सः प्रश्नः न युक्तः। पश्यतु, कश्चित् जनः चन्द्रः एकः इति जानाति, चन्द्रैकतत्त्वधीः स्थिरा भवति चेदपि तस्य द्विचन्द्रज्ञानम् अनुवर्तते। अङ्गुल्यवष्टम्भेन द्वौ चन्द्रौ इति ज्ञानं भवति। यस्य तद् ज्ञानं भवति सः एकश्चन्द्रः इति पूर्वं ज्ञानवान् न भवति वा? भवत्येव, चन्द्रः एक एव इति ज्ञानमस्ति। तथा ज्ञाने सत्यपि अङ्गुल्यवष्टम्भेन द्वौ चन्द्रौ इति तस्य ज्ञानं भवति। ज्ञायते वा? एवञ्च वाक्यार्थज्ञाने जातेपि भेदज्ञानस्य निवृत्ति न जाता इति न प्रष्टव्यम्, किन्तु अनुवर्तते एव। तर्हि अनुवर्तते चेत् अनेन औपनिषदज्ञानेन किं प्रयोजनं? वाक्यार्थज्ञानं जातं, तदनन्तरमपि अनुवर्तते चेत् तर्हि अस्य किं प्रयोजनं चेत् भवति? अनिवृत्तमपि छिन्नमूलत्वेन बन्धाय न भवति। भेदज्ञानम् अनुवर्तते। भेदज्ञानस्य मूलं भेदवासना, द्वैतवासना। द्वैतवासना तु गता, द्वैतवासना गता इति कृत्वा पुनर्बन्धाय न भवति। चिन्तिकालो एवं भवति। यथा चन्द्रद्वित्वज्ञानस्थले द्वौ चन्द्रौ इत्यस्य ज्ञानं भवति गणिता, तेन तस्य हानिः न भवति। न केवलं तत् पश्यतु, नायं सर्पः इति बुद्धिर्भवति, तथापि सर्पाकृतिः कश्चित् पदार्थः पूर्वं पुरतः स्थापितः। अयं सर्पः इति बुद्धिर्भवति। अनन्तरं तु भवति अयं सर्पः, पूर्वं सर्पः न इति मया ज्ञातं किल, अयं कथं सर्पः भवितुमर्हति, अयं सर्पः कथं भवितुमर्हति इति ज्ञानं भवति। तेन किम् आयाति? सर्पज्ञाने सत्यपि पलायनादिकं नास्ति। कुतः? मूलं छिन्नं, सा संस्कारः खण्डितः। तद्वत् अत्रापि इति वदति, भेदवासनायाः गतत्वात्, भेदवासना वाक्यार्थज्ञानमात्रेण गता, भेदवासना वाक्यार्थज्ञानमात्रेण गता इति कृत्वा भेदवासना यावत्पर्यन्तं गच्छति तावत्पर्यन्तं वाक्यार्थज्ञानमेव न जायते इति एकः पक्षः। वाक्यार्थज्ञानं जायते चेत् तेन वाक्यार्थज्ञानेन भेदवासना गच्छत्येव। तर्हि भेदवासना गच्छति चेत् कथं लोके भेददर्शनं भवति चेत्, भेददर्शनं कुतः भवति इति चेत्, भेददर्शनं तत्र किं भवति, द्विचन्द्रज्ञानादिवृत्तिवत् भवति। तेषां पक्षे एवम् उच्यते, दग्धपटन्यायः, तत्र चक्रन्यायः इति उच्यते। चक्रं दण्डेन तत्र भ्रमितं भवति चेत् अनन्तरं हस्तः त्यक्तः
दण्डोऽपि त्यक्तः किञ्चित् कालं भ्रमित्वैव चक्रं तिष्ठति तद्वत् एकः पटः अयं पटः इति बुद्धिर्जातः सः पटः दग्धश्चेत् तत्र दग्धे पटे तत्र अयं पटः इति बुद्धिर्भवति आकृतिविशेषेण तद्वत् अत्र भवितुमर्हति इति तत्र खण्डनं करोति सत्यां सामग्र्यां ज्ञान अनुत्पत्ति अनुपत्तेः प्रथमपक्षः आयुक्तः सामग्री अस्ति चेत् ज्ञानं न भवति इति कथम् इति तत्र न्यायानुगृहीतवाक्यमेव सामग्री न्यायः इति शब्दः वर्तते न्यायः इति शब्दस्य कोऽर्थः ज्ञायते वा अत्र मीमांसाशास्त्रे अनन्तरं वेदान्ते न्यायसहितवाक्यं शाब्दबोधं जनयति इति लिखन्ति कुमारिलभट्टवार्तिके वर्तते किमिति तत्र न्यायपर्यालोचनया वाक्यं शाब्दबोधं जनयति न्यायः नाम कः इति चेत् तत्र आकाङ्क्षा योग्यता तात्पर्यम् इत्यादिकं वर्तते किल तत्परामर्शः एव न्यायः इत्यत्र उच्यते न्यायशब्देन अतः न्यायशास्त्रे न्यायशब्दः नास्ति अत्र शाब्दबोधसामग्र्यां न्यायस्य प्रवेशः नास्ति तथा श्लोकः वर्तते न्यायसम्पादितं व्यक्ति पश्चात् वाक्यार्थबोधकम् इति प्राचीनश्लोकः वर्तते अस्तु सत्यामपि विपरीतवासनायाम् आप्तोपदेशलिङ्गादिभिः बाधकज्ञानोत्पत्तिदर्शनात् तत्र वदति सामग्री अस्ति चेत् कार्यं भवति विपरीतवासना अस्ति चेदपि आप्तोपदेश लिङ्गादिभिः बाधकज्ञानोत्पत्ति भवितुमर्हति उदाहरणम् उच्यते अस्य अयं सर्पः इति विपरीतवासना वर्तते परन्तु कश्चित् आप्तः वदति नायं सर्पः इति वदति नायं सर्पः विलक्षण आकारवत्वादिति अनुमानेनापि अनुमितिः भवति अतः बाधकज्ञानं तावत् विपरीतवासनायां सत्यां न भवति इति वक्तुं न शक्यते सः उक्तवान् वाक्यार्थज्ञानं जातमेव द्वितीयपक्षः परन्तु अनादिवासना मात्रया अनुवर्तते अल्पम् अनुवर्तते तेन अनादिवासनया मात्रया इत्यस्ति किल अनादिवासनया मात्रया भेदज्ञानम् अनुवर्तते इति वासना तावत् ईषदनुवर्तते भेदज्ञानमपि अनुवर्तते इत्यपि अर्थः अथवा मात्रया अनादिवासनया भेदज्ञानम् अनुवर्तते इति वक्तुं शक्यते तत्र वदति विचन्द्रज्ञानदृष्टान्तेन भवता किमुक्तम् तत्र भेददर्शनं भवितुमर्हति इत्युक्तम् सः वदति विचन्द्रज्ञानदृष्टान्ते कारणकलापः वर्तते अङ्गुल्यवष्टम्भादि अत्र किं कारणं वर्तते विना कारणम् अनुवर्तते इति कथं वक्तुं शक्यते भेदवासना तु गता इति चेत् सः वदति मात्रया भेदवासना अनुवर्तते इति तत्र वदति मात्रया भेदवासना अनुवर्तते इति वक्तुं न शक्यते यदि भेदवासना अपि मिथ्यापदार्थः यदि वाक्यार्थज्ञाने जातेपि भेदवासनाख्य मिथ्यापदार्थः न गच्छति तर्हि केन गच्छति भेदज्ञानसामग्र्या अपि वासनायाः मिथ्यारूपत्वेन ज्ञानोत्पत्त्यैव निवृत्तत्वात्
ज्ञानोत्पत्तावपि मिथ्यारूपायाः तस्याः अनिवृत्तौ निवर्तकान्तराभावात् कदाचिदपि नास्याः वासनायाः निवृत्तिः इति किल ज्ञानोत्पत्तावपि मिथ्यात्वे विशिष्टायाः तस्याः भेदवासनायाः निवृत्तिः इति न भवति तर्हि निवर्तकान्तराभावात् कदाचिदपि वासनायाः निवृत्तिः न भवति। भेदवासना मात्रया अनुवर्तते इति पक्षः इदानीं खण्डितः। तत्र वदति वासना अनुवर्तते इति न वदामि, वासना कार्यं भेददर्शनम् अनुवर्तते इति अहं वदामि। तर्हि बालिशभाषितम्। कारणं विना कार्योत्पत्तिं भवान् वदति, कारणं विना कार्योत्पत्तिं भवान् वदति, बालिशभाषितम् इत्यस्य अर्थः। तत्र द्विचन्द्रज्ञानस्थले कथं भवति चेत् तत्र वदति तत्र कारणमस्ति, बाधकज्ञानम् एकश्चन्द्रः इति। एकश्चन्द्रः इति बाधकज्ञाने सति मिथ्याज्ञानहेतुभूतः परमार्थतिमिरादिः दोषः ज्ञानबाध्यत्वेन न अभिमतः। पश्यन्तु, परमार्थपदार्थः ज्ञानबाध्यो न, परमार्थ तिमिरादिपदार्थः तत्र वर्तते। अतः बाधकसन्निधानेपि एकश्चन्द्रः इति बाधकज्ञाने सत्यपि द्वौ चन्द्रौ इति बुद्धिः भवति। मया तु अङ्गुल्यवष्टम्भः इत्युक्तं, तिमिरदोषः तिमिरादिः इति अस्ति, अङ्गुल्यवष्टम्भेनापि भवति, तिमिरदोषेणापि भवति। अतः तत्र तिमिरदोषो नाम तत्र अक्षिणी कश्चित् दोषः, येन दोषेण पदार्थाः द्विधा दृश्यन्ते। अस्माकमपि अनुभवे वर्तते, मम अनुभवे वर्तते। तत्र दूरात् पश्यामि चेत् तत्र 1, 2, 3 इति संख्या भवति चेत् एकम् इति लिखितं चेत् मम तावत् एक इति संख्या द्विधा भासते। अक्षिणी उपनेत्रं नास्ति चेत् द्विवारम् एकं तत्र स्थापितम् इति भाति। तद्वत् अत्र तिमिरदोषेण द्वौ चन्द्रौ इति बुद्धिः भवितुमर्हति, तत्र मिथ्याज्ञान अनुवृत्तिः भवितुमर्हति। तर्हि मिथ्याज्ञानम् अनुवर्तते चेत् तत् फलं भवति वा इति चेत् प्रबलप्रमाणबाधितत्वेन भयादिकार्यं तु न जायते। अयम् आशयः। प्रबलप्रमाणबाधितत्वं नाम द्वौ चन्द्रौ इति ज्ञानम् अप्रामाण्यज्ञान आस्कन्दितं जातम्। अप्रामाण्यज्ञान आस्कन्दितत्वात् अस्य ज्ञानस्य भयं वा पलायनं वा ज्ञानं भवति। अपि च भेदवासना निरसनद्वारेण ज्ञानोत्पत्तिं ये स्वीकुर्वन्ति तेषां पक्षे कदाचिदपि ज्ञानोत्पत्तिः न भवति। कथं? भेदवासना तावत् अनादिकालेन उपचिता, सा अपरिमिता। तत्र तद्विरोधि भावनायाश्च अल्पत्वात्, तद्विरोधिनी ध्यानरूपा या भावना सा तु अल्पा। अनादिकाल उपचिता या भेदवासना सा अनया भावनया कथं तत्र निरस्यते ज्ञातं वा? तत्र बाध्यबाधकभावे परिमाणविशेषोऽपि तन्त्रं वर्तते। अतः वाक्यार्थज्ञानात् अन्यदेव। तर्हि एतावत्पर्यन्तम् अद्वैतमतस्य खण्डनं वर्तते। वाक्यार्थज्ञानात् भिन्नमेव ध्यान उपासनादि शब्दवाच्यं वेदान्तवाक्यैः विधित्सितं नाम कर्तव्यतया उक्तम्। तथा च श्रुतयः विज्ञाय प्रज्ञां कुर्वीत
विज्ञाय इत्यस्य विज्ञाय इत्यनेन मरणपर्यन्तं ज्ञानम् उच्यते। यः मरणपर्यन्तं ज्ञानवान् सः प्रज्ञां कुर्वीत, ध्यानं कुर्वीत। अनुविद्य विजानाति, अनुविद्य वर्णनं कृत्वा विजानाति। ओमित्येव आत्मानं ध्यायथ इति ध्यानवाचकशब्द एव प्रयुक्तः। पूर्वं तु विजानाति प्रज्ञा इति शब्दः प्रयुक्तः, साक्षादेव ध्यानवाचकशब्दः प्रयुक्तः। निचाय्यतं मृत्युमुखात् प्रमुच्यते। निचाय्य नाम दर्शनसमानाकार ज्ञानं। चायुर् दर्शने धातु। निचाय्य दर्शनसमानाकार ध्यानं प्राप्य मृत्युमुखात् प्रमुच्यते। आत्मानमेव लोकम् उपासीत। मया पूर्वमेव उक्तं लोकशब्दस्य तावत् लोक्यते इति व्युत्पत्त्या फलमर्थः इति। आत्मानमेव लोकम् उपासीत इत्यस्ति। आत्मानमेव लोकम् उपासीत इत्यत्र आत्माख्यं यत् फलं तस्य उपासनं कार्यमित्यर्थः। अत्र उपासनशब्दः वर्तते। आत्मावारे द्रष्टव्य श्रोतव्यो मंतव्यो निधिध्यासितव्यः इति। अरे मैत्रेयी, आत्मा द्रष्टव्यः, श्रोतव्यः, मंतव्यः, निधिध्यासितव्यः। याज्ञवल्क्यस्य वचनं बृहदारण्यके। एतद् वाक्यार्थः मया अग्रे वक्ष्यते। भगवतैव अत्र विव्रियते, तदुपरि श्रुतप्रकाशिकानुसारेण अस्माभिः उच्यते। सोन्वेष्टव्यः सविजिज्ञासितव्यः। अत्र अन्वेष्टव्यशब्दस्य मन्तव्यः इत्यर्थः। सविजिज्ञासितव्यः इत्यत्र ध्यातव्यः इत्यर्थः लभ्यते। तत्र वदति निधिध्यासितव्यः इत्यस्ति किल। सोन्वेष्टव्यः सविजिज्ञासितव्यः। निधिध्यासितव्यः इति कुत्रचित् उक्तं। कुत्र? बृहदारण्यके। तदनुसारेण सर्वत्र विजानाति इत्यत्र, प्रज्ञां कुर्वीत इत्यत्र, तादृशस्थले निधिध्यासनमेव अर्थः इति वक्तव्यः। तत्र ऐककण्ठ्यं कर्तव्यम्। एकत्र निचाय्य इत्यस्ति, एकत्र ध्यायथ इत्यस्ति, अपरत्र उपासीत इत्यस्ति। एतत् सर्वम् एकार्थकं कदा भवति? दर्शनसमानाकारध्यानम् इति अर्थः स्वीक्रियते इति भवति। तदनन्तरं प्रज्ञां कुर्वीत, विजानाति इत्यादिकमस्ति। तत्रापि प्रज्ञा विजानात्यादेः कः अर्थः? दर्शनसमानाकारज्ञानम्। एवञ्च दर्शनसमानाकारज्ञानमेव मोक्षसाधनं विधीयते। तर्हि श्रोतव्यः इत्यस्ति किल। श्रोतव्यो मंतव्यो निधिध्यासितव्यः इति वाक्ये श्रोतव्यः इत्यस्ति, मंतव्यः इत्यस्ति, मंतव्यः इति। तयोः विधेयत्वं कुतः नास्ति इति चेत् अस्माभिः पूर्वमेव उक्तं, पुनः अत्र उच्यते। स्वाध्यायस्य अर्थपरत्वेन स्वाध्यायः अर्थपरः। नाम वेदः अध्ययनेन संस्कृतः। संस्कृतः वेदः उत्तरत्र उपयुज्यते किल। अस्माकं सिद्धान्तेपि सम्प्रदाये पथसंस्कारः इति उच्यते। संस्कारः इति शब्दः तत्र वर्तते। तेन अयं संस्कृतः भवति चेत् उत्तरत्र अस्य योग्यता भवति। उत्तरत्र योग्यता भवति। प्रसिद्धा योग्यता वर्तते, महान् अस्य पाठः कर्तुं शक्यते। किन्तु साधारणं सर्वाराधनं कर्तुं शक्यते, भगवद् आराधनं कर्तुं शक्यते, अन्येषु कार्येषु योग्यता भवति किल। तद्वत् स्वाध्यायः अध्ययनेन संस्कृतः भवति चेत् तेन किं प्रयोजनम्? अर्थज्ञानं सम्पादनीयं, तेन तत्र कृत्वनुष्ठानं कर्तव्यम् इति अस्ति किल। प्रयोजन अधीतवेदः पुरुषः प्रयोजनवत् अर्थ अवबोधित्वदर्शनात् वेदः
अधीतवेदः पुरुषः किं करोति तत्र अयं वेदः प्रयोजनवत् अर्थम् अवबोधयति इति अवगच्छति अनन्तरं निर्णयं कर्तुं स्वयमेव श्रवणे प्रवर्तते अतः श्रवणं रागप्राप्तं तदनन्तरं श्रवणप्रतिष्ठार्थं मननं करोति अतः मन्तव्य इति च अनुवादः तस्मात् ध्यानमेव विधीयते अत्र किञ्चित् स्वारस्यम् तत्र चायुर्दर्शने इत्युक्ते किल वस्तुतः चायुर्दर्शने इति पाठः नास्ति चायुर्पूजा निशामणयोः इत्यस्ति निशमनं नाम श्रवणं निशामनं नाम दर्शनं निशमयति इत्युक्तौ शृणोति इत्यर्थः निशामयति इत्युक्ते पश्यति इत्यर्थः अतः चायुर्दर्शने श्रुतप्रकाशिकायाम् उक्तं तद् अर्थानुवादः भावप्रकाशिकायां चायुर्पूजा दर्शन निशामणयोः इत्यस्ति निशामनं नाम दर्शनं किल अतः टीकाकारे तथा उक्तम् इत्युक्तम् अत्र स्वारस्यं ध्यानं विधीयते इत्युक्ते किल ध्यानवाचकपदं कुत्र अस्ति निधिध्यास्तव्यः इत्यस्ति तत्र सन्नन्तप्रयोगः अस्ति तेन तु इच्छापूर्वकं कर्तव्यं ध्यानं कर्तव्यमिति लभ्यते अस्तु ध्यानमेव विधीयते द्रष्टव्यः इत्यस्ति किल तस्य कथम् अन्वयः इति चेत् अग्रे वक्ष्यते तथापि अहं वदामि इदानीमेव द्रष्टव्यः निधिध्यास्तव्यः इति पदद्वयेन दर्शनसमानाकारं ज्ञानं विधीयते इति महान् मीमांसान्यायसञ्चारः अत्र वर्तते द्रष्टव्यः निधिध्यास्तव्यः इति पदद्वयेन किञ्चित् कथं विधातुं शक्यते चेत् खण्डदेवाचार्येण खण्डनं कृतम् आस्त्यखण्डनं न कृतं पार्श्वदासमिश्रेण स्वीकृतं खण्डदेवाचार्येण खण्डनं कृतम् भगवता तावत् पार्श्वदासमिश्रादिभिः प्राचीनैः अङ्गीकृतमिति कृत्वा इयं रीतिः अनुसृता वर्तते अतः इयं मीमांसकसम्मता पद्धतिः कथम् अङ्गीकृतम् इति चेत् अर्धम् अन्तर्वेदी विनोति अर्धं बहिर्वेदी इति एकं वाक्यमस्ति तत्र अर्धम् अन्तर्वेदी वेद्याः तत्र अर्धं बहिर्वेदी रूपस्य स्थापनार्थं तत्र वाक्यद्वयेनापि किं लक्ष्यते स्थलविशेषः लक्ष्यते इत्युक्ते अन्यथा वाक्यद्वयेन किं विधातुं शक्यते वाक्यलक्षणापक्षः मीमांसकानां स्थलविशेषः लक्ष्यते स्थानविशेषः लक्ष्यते तद्वत् अत्रापि निधिध्यास्तव्यः द्रष्टव्यः इति पदद्वयेनापि दर्शनसमानाकारज्ञानं लक्ष्यते इति एका रीतिः वेदान्तदेशिके शब्ददोषण्यां किम् उक्तम् अग्नये पथिकृते पुरोडाशमट्टाकपालं निरूपयति तत्र अग्नये पथिकृते इति पदद्वयं विभक्त्यन्तद्वयं दृश्यते तथापि पथिकृत्वविशिष्ट अग्निः देवता पदद्वयेनापि एका देवता यदि समर्प्यते तद्वत् पदद्वयेनापि मिलित्वा एकपदार्थः विधातुं शक्यते लक्षणां विनैव इति सोऽपि कश्चित् पक्षः उक्तः वर्तते आहत्य दर्शनसमानाकारज्ञानम् अत्र विधीयते इति पक्षः श्रुतप्रकाशिका सम्मतः इति वक्ष्यति च इति वदति आवृत्तिः असगदुपदेशात् इति सूत्रं चतुर्थाध्यायस्य प्रथमं सूत्रम् अत्र शङ्करभाष्यस्य अस्माकं च भेदः वर्तते अर्थवर्णने आवृत्तिः असकृत् उपदेशः इति अस्माकं भाष्यस्य रीतिः असकृदावृत्तिः कर्तव्या असकृदावृत्तं ज्ञानमेव मोक्षसाधनं कुतः उपदेशात्
असकृतावर्तमेव ज्ञानं मोक्षसाधनं कुतः उपदेशात् इति भाष्यकारैः भृतं। तदेव अत्र विवृणोति। तदिदम् अपवर्गोपायतया विधिस्थितं वेदनम् उपासनमित्यवगम्यते। इदमपि सूक्ष्मं वर्तते। अत्र तत्त्वमुक्ताकलापे उक्तं वर्तते, अग्रे आगच्छति, परन्तु अयं निर्णयः तत्त्वमुक्ताकलापे वर्तते, भाष्यकारसम्मतः निर्णयः। भक्तिः इति वर्तते। भक्तिः मोक्षसाधनमिति वयं वदामः। वेदान्तदेशिकैः उपासनं मोक्षसाधनम् इति उच्यते। उपासनं च भक्तिरेव, तत्र कोऽपि भेदः नास्ति, परन्तु ज्ञानम् इति सामान्यशब्दः, ध्यानमिति सामान्यशब्दः। ध्यानस्यैव काचित् दशा भक्तिः। प्रीतिविशिष्टं ध्यानं भवति चेत् भक्तिः इति उच्यते। भक्तिरेव मोक्षसाधनम् इति भाष्यपङ्क्त्या लभ्यते। उपासनम् अस्ति किल, उपासनमपि ध्यानमेव। उपासना अनन्तरं भक्तिः इति आपादतः प्रतीयते अस्माकं, परन्तु तथा नास्ति। उपासनमेव भक्तिः, उपासनमेव अन्तिमपर्व इति वेदान्तदेशिकैः अत्र निरूपितं वर्तते। तद् अस्माभिः तत् स्थापनीयं। तत् उपोद्बलकं वाक्यमपि श्रुतप्रकाशिकायां कुत्रचित् वर्तते, ज्ञायते वा? इदानीं पश्यतु, आवृत्तिरसकृत्। आवृत्तिः उक्तवतं किल, आवृत्तिरसकृत्। आवृत्तिः इत्युक्तौ ध्यानम्। आवृत्तिरसकृत् इति किमर्थं वक्तव्यम्? तत्र उच्यते, आवृत्तिः नाम दुरभ्यासादिकम् अभ्यासः। द्विवारं भगवतः चिन्तनं कृत्वा उपासनं जातमिति कश्चित् चिन्तयेत्, अतः असकृदावृत्तिः। इदम् असकृदावृत्तं ज्ञानमेव मोक्षसाधनमिति कथं ज्ञायते चेत् उपदेशात् विद्युपास्योः व्यतिकरेण उपक्रम उपसंहारदर्शनात् इत्यस्य व्याख्यानम्। उपदेशादित्यस्य व्याख्यानं विद्युपास्योः, विधि धातुः उपास्य धातुः। ज्ञायते वा? इदानीं भाष्यकारस्य अभिप्रायः ज्ञायते वा? उपासनमेव मोक्षसाधनमिति वदति भाष्यकारः। भक्तिः मोक्षसाधनं न इति अर्थः नास्ति। उपासनं भक्त्यपेक्षया किञ्चित् अपरं पर्व इति न चिन्तनीयम्। विधिः अत्यन्तं सामान्यशब्दः, उपासिः अत्यन्तं विशेषशब्दः इति अभिप्रायः। तत्र पश्यन्तु, व्यतिकरेण, व्यतिकरः नाम पर्यायतया अत्र तत्स्थाने इदं, तत्स्थाने इदं, एतस्य स्थाने तत्। मनोब्रह्मेत्युपासीत इत्यारभ्यते। अनन्तरं भाति च तपति च कीर्त्या यशसा ब्रह्मवर्तसेन एवं वेद। तत्र पश्यतु, वेद इति समापयति, आरम्भे उपासीत इति वदति। कीर्तिः यशः इति पदद्वयमस्ति। तत्र विक्रमेण भवति चेत् तत्र यशः, दानादिना लभ्यते किल, तद् कीर्तिः। सामान्यतः अस्माकं कश्चित् प्रश्नः भवति किल, कीर्त्या यशसा इति श्रुतिः कथं वदति? कीर्ति यशश्च एकमेव किल चेत् विक्रमेण भवति चेत् यशः, वितरणादिना भवति चेत् कीर्तिः। अनन्तरं न स वेद अकृत्स्नो ह्येषः आत्मेत्येव उपासीत इति वाक्यमस्ति। न स वेद इति ततः पूर्वम् अथयोः अन्यां देवताम् उपास्ते अथ योन्यां देवताम् उपास्ते अन्योसौ अन्योहमस्मि इति न स वेद। पश्यतु, देवता नाम परमात्मने उच्यते, सः अन्यः अहमन्यः इति रीत्या यदि कश्चित् उपास्ते सः न स वेद। उपास्ते न स वेद, सः न उपास्ते। पूर्वम् उपास्ते इत्युक्तं, सः न स वेद न उपास्ते।
कथमुपासनीयं कथम् उपासितव्यम् आत्मा इति उपासितव्यम् अहम् इति उपासितव्यम् अत्र पश्यन्तु यस्तद्वेद यत्सवेद समया यदुक्तः इत्यत्र पश्यतु यः रैकवृत्तान्ते अपशूद्राधिकरणे इदं वाक्यं यस्तद्वेद यः रैक्वः तद्वेद ब्रह्मवेद यत् ब्रह्म सः रैक्वो वेद सः एतत् सः रैक्वः एतत् वेद्यं ब्रह्म च मया उक्तम् उक्तः इत्यत्र उक्तम् इति स्यात् नपुंसकम् अनपुंसकेन इति सूत्रेण उक्तम् इति स्यात् श्रुतौ प्रश्नः न कर्तव्यः सः रैक्वः वेद्यं ब्रह्म च मया उक्तम् इति तत्र पश्यतु वेदशब्दः आरम्भे अस्ति अनुमयेतां भगवो देवतां शाधि मे भगवन् एतां देवतां मे अनुशाधि यां देवताम् उपास्य अनुशाधि नाम वद इत्यर्थः उपदिश इत्यर्थः यां देवताम् उपास्ते यत् उपासनशब्दः वर्तते ध्यानं नाम तैलधारावत् अविच्छिन्नस्मृतिसन्ततिः तैलधारावत् अविच्छिन्नस्मृतिसन्ततिः ज्ञायते खलु तत्र अविच्छिन्न इति शब्देन विजातीयप्रत्ययान्तर व्यवधानाभावः विवक्षितः विजातीयप्रत्ययान्तरेण व्यवधानाभावः अत्र विवक्षितः तदेव ध्रुवा स्मृतिः उच्यते स्मृतेः ध्रुवत्वं नाम विजातीयप्रत्ययान्तर अव्यवहितत्वम् स्मृतिलम्भे सर्वग्रन्थीनां विप्रमोक्षः स्मृतिः यदि भवति तदानीं सर्वग्रन्थयः ग्रन्थिः नाम संसारस्य पर्यायशब्दः संसारे तु ग्रन्थिः भवति किल अस्माकं भाषायां मुडिच्चु इत्युच्यते खलु सर्वमपि सर्वग्रन्थिविमोक्षः भवति कदा भवति ध्रुवस्मृतिः भवति चेत् ध्रुवस्मृतिर्नाम दर्शनसमानाकारज्ञानं ध्रुवाया स्मृते अपवर्गोपायत्वश्रवणात् सा स्मृतिः दर्शनसमानाकारा भवति विद्यते हृदये ग्रन्थि छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे दृष्टे नाम तत् दर्शनशब्दः वर्तते पूर्वं तु ध्रुवा स्मृतिः वर्तते स्मृतिः दर्शनसमानाकारा स्मृतिः दर्शनं स्मृतेः दर्शनत्वं कथं भवति स्मृतेः दर्शनत्वं तु कदापि न भवति दर्शनसमानाकार इत्युच्यते अत्र वादावल्यां दर्शनसमानाकारस्मृतिः इति कथनकाले तैः एवम् उक्तमस्ति विशदतम ज्ञानम् अस्ति किल स्मृतिः विशदतमज्ञानमेव विशदतमस्मरणमेव अत्र दर्शनसमाकारम् इत्युच्यते भवन्तः जानन्ति अत्र उदाहरणं तु मया सर्वदा उच्यते यशोदा सर्वदा कृष्णं ध्यायति तस्य चिन्तने सर्वदा कृष्णः वर्तते तदानीं किं भवति कृष्णः पुरतः तिष्ठतीव मीरा इति वदन्ति तस्याः पुरतः सर्वदा कृष्णः दृश्यते इति वृक्षे वृक्षे च पश्यामि चेरकृष्णाजिनाम्बरम् इति तु भ्रमः तत् भ्रमदृष्टान्ततया उक्तं खलु वृक्षे वृक्षे च पश्यामि इति ज्ञायते किल सः जानाति तद् मारीचस्य वचनं मारीचः प्रेषितः तत्र किमपि वञ्चनं कर्तुं तावदति वृक्षे वृक्षे च पश्यामि चेरकृष्णाजिनाम्बरम् इति सर्वत्र वृक्षे अहं भगवन्तं पश्यामि तत् भयात् जातं तत् भ्रमात्मकज्ञानं तत्र तु भ्रमः नास्ति योगिनः भ्रमः भवति वा परन्तु अनन्ताचार्यैः किमुक्तं दर्शनसमानाकारज्ञानं नाम कोऽर्थः लौकिकविषयताशाली प्रत्यक्षमिति लिखितम् परन्तु अस्मदाचार्यस्य तथा न स्वीक्रियते प्रत्यक्षभिन्ने ज्ञाने लौकिकविषयताशालित्वं तु वक्तुं न शक्यते तैस्तु कथञ्चित् तेषां वचनं वैभववादः अस्तु दृष्टे परावरे
दर्शनसमानाकारज्ञानविषये परावरे परे अवराः यस्य लोके परत्वेन अभ्युपगताः तत्र देवतान्तराणि सर्वाण्यपि यस्य भगवतः अपेक्षया अवराणि भवन्ति। सः परावरः परमात्मा श्रेयस्पतिः इत्यनेन ऐकार्थ्यात्। एवञ्च सति आत्मावारे द्रष्टव्या इत्यत्र निधिध्यासनस्य दर्शनसमानाकारता विधीयते। इदानीं कश्चित् प्रश्नः किमर्थम् एवं विधातव्यम्, एवं विधिः किमर्थम्? ध्यानमपि तत्र रागतः प्राप्तुं भवतु। मया ह्यः उक्तम्, अस्माकं सिद्धान्ते मरणपर्यन्तमेव रागतः प्राप्तं, ध्यानं रागतः प्राप्तं न इत्युक्तम्। ध्यानं रागतः प्राप्तं न इत्युक्तं, कुतः तत् इति प्रश्नः भवति किल? तत्र प्रश्नः भवति, समाधानं किम् इति चेत् श्रवणं मननं च रागतः प्राप्तमिति वक्तुं शक्यते। अस्माभिः तत्र विधेयतया विच्यमानं ध्यानं तु केवलध्यानं न। पश्यतु, मननं करोति, मननानन्तरं भगवान् एतादृशः भवति, रङ्गनाथः अत्यन्तं सुन्दरः भवति, तस्य तु स्मरणं सर्वदा भवति। அச்சுவை தவிர யான் போய் இந்திரலோகமாளும் அச்சுவை பெரினும் வேண்டேன் அரங்கவான் அகருளானே। तत्र तादृश चिन्तनं तेषां कथं भवति? तेषां सर्वदा चिन्तनं रङ्गनाथस्य विषये भवति। तर्हि स्वतः भवति यस्य तावत् तत्त्वज्ञानं जातम्, अस्माकं तत्त्वज्ञानं नास्ति, अतः रङ्गनाथस्य विषये कदाचित् स्मरणं भवति। तत्त्वज्ञानं येषां जातं तेषां तु रङ्गनाथः सर्वदा भवत्येव, ध्याने भवत्येव। किमर्थं तस्य विधानं कर्तव्यं? प्रश्नः ज्ञायते वा? तत्र अस्माभिः तादृशं तु नोच्यते किल। नित्यनैमित्तिककर्माणि वर्णाश्रम उचितानि सन्धिपत्योपकारकाणि भवन्ति यस्य उपासनस्य तादृशम् उपासनं विधीयते, अस्माभिः विधीयते इत्युच्यते। तत् वेदने वक्तव्यं वर्तते, तत् रागतः प्राप्तं न भवति इति शतदूषण्यां निर्णयः कृतः। अतः ध्यानस्य विधेयत्वं कथम् इति प्रश्नः न कर्तव्यः। तत्र अन्यः प्रश्नः कर्तुं शक्यते, अस्तु ध्यानमपि विधेयं भवतु, दर्शनसमानाकारज्ञानमपि विधेयं भवतु, सामान्यतः ध्यानमपि विधेयं भवतु, दर्शनसमानाकारज्ञानमपि विधेयं भवतु चेत् विकल्पः भवति। विकल्पश्चेत् अष्टदोषदुष्टत्वं भवति। अष्टदोषदुष्टत्वं मया पूर्वं भवतां सविधे उक्तमस्ति, त्रिभिः प्रयोगैः सम्पादनीयम् इति। अत्र श्रुतप्रकाशिकायां पङ्क्तिः अस्ति, पश्यन्तु। व्रीहिशास्त्रमस्ति, यवशास्त्रमस्ति, तत्र तस्य अष्टदोषदुष्टत्वं भवति। व्रीह्यनुष्ठाने यवशास्त्रस्य प्रामाण्यत्यागः, अविद्यमानस्य अप्रामाण्यस्य यवशास्त्रे कल्पना। यवानुष्ठाने तस्य यवशास्त्रस्य त्यक्तं प्रामाण्यं स्वीक्रियते, स्वीकृतं यत् अप्रामाण्यं तस्य त्यागः क्रियते। चत्वारो दोषाः, चत्वारोऽपि दोषाः यवशास्त्रे भवन्ति। यवानुष्ठानवेळा पुनः व्रीह्यनुष्ठानं करोति। तदानीं यवानुष्ठानवेळायां प्रथमप्रयोगे स्वीकृतव्रीहिशास्त्रप्रामाण्यमिदस्ति। यवानुष्ठानवेळायां तत्र यवानुष्ठानवेळा नाम द्वितीयप्रयोगः। तदानीं प्रथमप्रयोगे स्वीकृतं यत् व्रीहिशास्त्रप्रामाण्यं तस्य यवानुष्ठानवेळायां त्यागः, तद् अप्रामाण्यकल्पनं। तद् अप्रामाण्यकल्पनं ज्ञायते वा?
कल्पना च तृतीय प्रयोगे व्रीहिषु उपादीयमानेषु द्वितीय प्रयोगे स्वीकृत व्रीहिशास्त्र अप्रामाण्य त्यागः त्यक्त प्रामाण्य स्वीकारश्च इति तृतीय प्रयोगमाश्रित्यैव तत्र निर्वाहः कृतः अष्टदोषदुष्टत्वम् इदं ज्ञायते किल तत्र यवानुष्ठानवेलायामेव प्रथमप्रयोगे व्रीहिप्रयोगे स्वीकृतं यद् व्रीहिशास्त्रप्रामाण्यं तस्य यवानुष्ठानवेलायामेव परित्यागः इति अन्वयः परन्तु यद्वा प्रतिपत्तिबाधः अनुष्ठानबाधः अपूर्वबाधः फलबाधश्चेति एकैके शिरसि दोषचतुष्टयात् अष्टदोषदुष्टत्वम् इति तत्र प्रतिपत्ति अस्य उपादने किञ्चित् विलम्बः भविष्यति तत्र अरुणाधिकरणसरणिविवरण्याम् अस्य विवरणम् अस्ति अहम् अनन्तरं वदामि एवञ्च अष्टदोषदुष्टत्वं स्यात् अतः ज्ञानस्य दर्शनसमानाकारता विधीयते इतः परं प्रश्नः तत्र स्मृतेः दर्शनरूपता कथं भवति भावना प्रकर्षात् किञ्चित् कालम् उपविश्य भगवद्ध्यानं क्रियते चेत् तत्र भावना प्रकर्षः भवति किञ्चित् कालम् उपविश्य तत्र भावना क्रियते चेत् भावनायाः प्रकर्षो न भवति भावना प्रकर्षात् स्मृतेः दर्शनरूपता भवति ज्ञायते वा वाक्यकारेण यद् सर्वं प्रपञ्चितं वेदनम् उपासनं स्यात् तद्विषये श्रवणात् पश्यन्तु उपासनशब्दः एव वाक्यकारेण प्रयुक्तः निर्णयः पश्यन्तु उपासनशब्दः उपासनं तावत् अवान्तर तत्र किं भवति अवान्तरपर्व इति न मन्तव्यं वेदनम् उपासनं स्यात् सर्वासु उपनिषत्सु मोक्ष साधनतया विहितं वेदनम् उपासनमित्युक्तं सकृत्प्रत्ययं कुर्यात् शब्दार्थस्य कृतत्वात् तत्र प्रश्नः कृतः वाक्यकारेण वाक्यकारः नाम ब्रह्मनन्दी छान्दोग्यस्य वाक्यम् इति व्याख्यानं सकृत्प्रत्ययं कुर्यात् एकवारं जानीः शब्दार्थस्य कृतत्वात् प्रयाजादिवत् प्रयाजः कर्तव्यः इत्युच्यते कतिवारं प्रयाजः क्रियन्ते पञ्चापि यागाः मिलित्वा प्रयाजशब्दार्थाः भवन्ति तत्र समिदादियागः एकवारं क्रियते तावदेव किल पुनः पुनः प्रयाजः अनुष्ठीयन्ते वा तद्वत् ज्ञानं मोक्षसाधनम् एकवारं ब्रह्मणा ज्ञानं जातमस्य मोक्षः भविष्यति इति पूर्वपक्षं विधाय सिद्धन्तु नाम सिद्धान्तस्तु चर्चा उपासनशब्दात् उपासनमे शब्दः वर्तते अतः असृणुतावृत्तं वेदनमेव मोक्षसाधनम् इति उपासनं स्यात् ध्रुवानुस्मृतिः दर्शनात् निर्वचनाच्च उपासनम् एव ध्रुवानुस्मृतिः शब्देन उच्यते दर्शनात् लोके उपासनं नाम असदुदावृत्तमेव स्मरणम् उच्यते निर्वचनमपि श्रुतिवाक्यात् लभ्यते उपासनस्य निर्वचनं श्रुतिवाक्ये वर्तते किल स्वयं स्मृतिः दर्शनरूपा प्रतिपादिता दर्शनरूपता च प्रत्यक्षता भक्तिः अत्रैव स्वारस्यमस्ति उपासनस्य विषये उक्त्वा अनन्तरम् इदानीं भक्तिविषये वक्ष्यति अत एव सर्वेषां कश्चित् भ्रमः उपासनां भक्तेः पूर्वपर्व इति उपासनमेव विवृणोति भगवान् कथं चेत् प्रत्यक्षतापन्ना अपवर्गसाधनभूता ध्रुवानुस्मृतिः इदानीं तु विशिष्यते कथं नायमात्मा प्रवचनेन लभ्यः न मेधया न बहुना श्रुतेन यमैवैष वृणुते तेन लभ्यः तस्यैष आत्मा विवृणुते तनुं स्वाम् अयम् आत्मा प्रवचनेन न लभ्यः अयम् आत्मा प्रवचनेन न लभ्यः प्रवचनेन न लभ्यः उपसाहित्योत्सव तस्य उपन्यासः न कर्तव्यः इत्यर्थः नास्ति प्रवचनं नाम अध्यापनम् अध्यापनात् पूर्वं किं कर्तव्यं मननं कर्तव्यं
मननयन अलभ्यः परिशेषात् मेधाशब्दः ध्यानपरः न बहुना श्रुतेन श्रवणेन न लभ्यते। तर्हि कथं लभ्यते? श्रवणेन न लभ्यते, मननेन न लभ्यते, मेधया ध्यानेन न लभ्यते। वेदविरुद्धम् अस्ति कठोपनिषदि उक्तम् इति चेत् यमेवैष वृणुते तेन लभ्यः। अत्र भगवतः श्रीसूक्तिः अत्यन्तम् उत्कृष्टा। यमेव एष वृणुते तेन लभ्यः, यमेव एषः वृणुते, अयं भगवान् अयं मदीयः इति कञ्चित् वृणुते तस्य लभ्यः। तस्यैष आत्मा तेनैव लभ्यः, यमेव वृणुते तेन लभ्यः। तस्यैष आत्मा विवृणुते तनुं स्वां, स्वां तनुं प्रकाशयति। तत्र पुराणादिषु उच्यते किल, पुराणादिषु उच्यते भगवान् तावत् केचित् वर्तन्ते अत्यन्तं निम्नकुले जाताः, तेषामपि दर्शनं करोति, दर्शनं ददाति। बहुवारं तपश्च करोति कश्चित्, तस्मै स्वदर्शनं न प्रयच्छति। यमेव एष वृणुते तेन लभ्यः। सः किं करोति? अयं मदीयः, अस्मै अहं मम स्वरूपं प्रदर्शयामि। यत्र भगवान् दृष्टवान् इदं किमस्ति, तर्हि किमर्थम् अस्माभिः उपासनं कर्तव्यम्? सः यथेच्छं कमपि स्वीकृत्य करोति चेत् अस्माभिः किमर्थं कर्तव्यं? लोकेपि एवं वर्तते। गृहे ज्येष्ठाः भवन्ति, तत्र आवराः भवन्ति, 4-5 वा। प्राचीनकाले तत्र एकीकृत्य एव तत्र कुटुम्बकम् आसीत्। 5 वा 6 वा 7 वा 8 वा जनाः भवन्ति। ज्येष्ठाः ये भवन्ति गृहे, तेषां कुत्रचित् पक्षपातः भवति। सः तेषां शुश्रूषां सम्यक् कुर्यादिति निर्बन्धो नास्ति, सः शुश्रूषां न करोत्यपि। अन्ये केचित् सम्यक् शुश्रूषां कुर्युः, तेषां विषये पक्षपातः न भवति। तत्र कारणं किम् इति चेत् प्रारब्धमेव कारणम्, अन्यत् किं कारणं? यतः वयं सर्वे संसारिणः, अस्माकं बुद्धिः तथैव भवति। परन्तु भगवान् तथा करोति वा इति चेत् भाष्यं वर्तते, प्रियतमे एव हि वर्णीयो भवति यस्यायं निर्दिशे प्रियः स एवास्य प्रियतमो भवति। यथा अयं प्रियतमः आत्मानं प्राप्नोति तथा भगवान्, तथा स्वयमेव भगवान् प्रयतते इति भगवत एव उक्तम्। पश्यन्तु, प्रियतम एव हि वर्णीयो भवति। यः प्रियतमः वर्तते तस्य वर्णनं कुर्वन्ति जनाः। कः प्रियतमः भवति? यस्य अयं निरतिशय प्रियः स एव प्रियतमः भवति। इदानीं ज्ञातं वा? भगवान् उपायम् इच्छति इति ज्ञायते वा? यस्य अयं निरतिशय प्रियः भवति, यस्य, अतः किं भवति? अयम् उपासनं विहाय कथञ्चित् अटति तं भगवान् वृणोति इति न वृणुते इति तु नास्ति। परन्तु अयं न्यायः सर्वांशे प्रपत्तिविषये न भवति। प्रपत्तिविषये आचार्येण अनुष्ठानं क्रियते, आचार्येण क्रियते इति कृत्वा सः शिष्यः तथा तत्र अस्मिन् भगवति प्रीतिं न प्रदर्शयति चेदपि आचार्यवशात् सः गृह्यते इति वक्तव्यम्। परन्तु सः सर्वात्मना भगवद्विरोधी भवति चेत् तस्य किमपि न भवति, तस्य मुक्तिर्भवति इति अस्माकं सिद्धान्तः नास्ति। भगवद्विरोधी भवति आचार्यः, यतः आचार्यः एव न करोति। भगवद्विरोधी कश्चित् भवति, आसुरप्रकृतिः भवति, तस्य किमर्थं सः शरणागतिं कारयति? सः न भवति। अस्तु, यथा अयं प्रियतमः आत्मानं प्राप्नोति तथा स्वयमेव भगवान् प्रयतते। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं तदापि बुद्धियोगं तं येन मामुपयान्ति। अयं प्रियतमः भवति चेत् किं करोति भगवान्? तस्य कथञ्चित् उपरि नयनं कर्तव्यं, स्वयमेव प्रवर्तते। कथं? तेषां सततयुक्तानां
भाष्यमस्ति युक्तानां सततयोगं काङ्क्षमाणानाम् इत्यस्ति। आशंसायां भूतवच्च इति कर्तरिक्तप्रत्ययः सततयुक्तानाम् इत्यस्ति। आशंसायां भूतवच्च इति सूत्रं युजि धातुः तप्रत्ययः। सततयोगं ये काङ्क्षन्ति, काङ्क्षधातु परस्मैपदी भवति, तत्र आत्मनेपद्यपि भवति, परन्तु परस्मैपदित्वे एव स्वारस्यम् अधिकमिति वदन्ति। परन्तु बहुत्र तत्र आत्मनेपदं दृश्यते। अत्रापि टीकायां काङ्क्षमाणानाम् इत्यस्ति। तत्र तेषां प्रीतिपूर्वकं भजताम् अहं बुद्धियोगं ददामि। बुद्धियोगं नाम उपासनानिष्पत्तिं साधयामि। येन मा उपयान्ति ते, येन उपासनेन परिनिष्पन्नेन मां ते उपयान्ति इति अत्र भगवते उक्तं। प्रियो हि ज्ञानिनः अत्यर्थम् अहं स च मम प्रियः। अत्रैव तेन स्पष्टीकृतम्। ज्ञानिनः अहं यतः ज्ञानिनः अहम् अत्यर्थं प्रियः। प्रियो हि ज्ञानिनः अहम् अत्यर्थं प्रियः। अहं स च मम प्रियः। ही हेतु अवधारणे स च मम प्रियः। अतः भगवान् यः कोऽपि तस्मै प्रीतिं न प्रदर्शयति तस्य कृते सः वर्णयत्वबुद्धिमान् भवति इति नार्थः। तर्हि एतावता किम् उक्तमत्र चेत् दर्शनसमानाकारा बुद्धिः भक्तिरूपापन्ना भवेत्, प्रीतिविशिष्टा भवेत्। अत एव उच्यते प्रीतिपूर्वमनुध्यानं भक्तिरित्यभिधीयते। स्नेहपूर्वमिति पाठः वर्तते। अतः साक्षात्काररूपा स्मृतिः स्मर्यमाणा अत्यर्थप्रियत्वेन स्वयमपि अत्यर्थप्रिया यस्य स एव परेण आत्मना वर्णीयो भवति इति तेनैव लभ्यते परः आत्मेत्युक्तं भवति। अस्माकं सिद्धान्तस्य परमं सारमिदम्। अत्र अत एव श्रीभाष्यकारपङ्क्तिः पश्यताम् अत्यन्तं तत्र किं भवति, ऊर्जस्वती भवति। अत्र स्वारस्यमस्ति। साक्षात्काररूपा स्मृतिः, रूपा स्मृतिः, साक्षात्कार समाना या स्मृतिः स्मर्यमाण अत्यर्थप्रियत्वेन, नाम स्मर्यमाणः अत्यर्थप्रियः यस्याः सा। स्मर्यमाणः अयं भगवान् अत्यर्थप्रियः कस्य? स्मृतेः न, उपासकस्य स्मर्यमाण अत्यर्थप्रियकत्वं स्मृतेः वर्तते। अत्यर्थप्रियविषयकस्मृतिरूपत्वं वर्तते। प्रियविषयकस्मृतिरूपत्वं यदि भवति तर्हि स्वयमपि अत्यर्थप्रिया यस्य, नाम स्मर्यमाणः अत्यर्थप्रियः भवति उपासकस्य। स्मर्यमाण अत्यर्थप्रियकत्वम् उपासनस्य जातं, स्मृतेः जातम्। अतः किं जातम्? अयं पुरुषः इमां स्मृतिम् अत्यन्तम् इच्छति। अत एव मया सर्वदा आनन्दाश्रीसूत्रे प्रीतिकारितम् अयम् अनुभवन्नेव अत्यन्तं प्रीत्यैव इदं स्मरणं कुर्वन् अस्ति। यतः स्मर्यमाणः अत्यर्थप्रियश्चेत्, तद् पश्यतु, यशोदा वर्तते। यशोदायाः अत्यर्थं प्रियः कृष्णः। कृष्णः यदि अत्यर्थं प्रियः तर्हि कृष्णविषयकस्मरणमपि यशोदायाः अत्यन्तं प्रियं भवति किल। इदानीं केषाञ्चित् विषये स्मर्तुमेव वयं नेच्छामः। तत् स्मरणं मम मास्तु। केषाञ्चित् विषये वा, अथवा कदाचित् अस्माकं काचित् दुर्घटना जाता। मम बाल्ये कदाचित् तत्र यानं किञ्चित् आगतं, तत्पुरतः अहं पतितः। दैवात् तद् यानं तत्र स्थगितं, बृहद्यानं स्थगितम्। अनन्तरम् अन्ये सर्वे आगत्य माम् अन्यत्र स्थापितवन्तः बाल्ये।
सा घटना यदि मया स्मर्यते तर्हि मम सन्तोषः भवति वा? कथञ्चित् मया तत्र भगवतः अनुग्रहेण मम एवं बहिरागतं मया बुद्धिर्भवति किल। परन्तु आचार्याणां विषये अस्माभिः चिन्त्यते इति मन्यते। तदानीं किं भवति, तत् स्मरणमपि अत्यर्थप्रियं भवति। स एव परेण आत्मना वर्णीयो भवति। यस्तावत् स्मृतिमपि भगवत् स्मृतावपि अत्यन्तं प्रीतिम् आवहति, तमेव सः वृणुते, तेनैव लभ्यते परः आत्मा इत्युक्तं भवति। अनेन किम् आयातं, नायमात्मा प्रवचनेन लभ्या न मेधया नभो श्रुतेन इति केवलमननेन, केवल श्रवणेन, केवल ध्यानेन न लभ्यते। प्रीतिरूपापन्न भक्तिरूपापन्न ध्यानादिनैव लभ्यते इत्यर्थः। एतत् मीमांसान्यायः कश्चित् अस्ति अत्र। कुत्रचित् निषेधः वर्तते, केवलस्य निषेधः भवति, विशिष्टं तु इष्यते भवतु। अत्र एवं रूपा ध्रुवानुस्मृतिरेव भक्तिशब्देन अभिधीयते। उपासनपर्यायत्वात् भक्तिशब्दस्य इयं भक्ति उपासनमेव। उपासनपर्यायत्वात् भक्तिशब्दस्य भक्तेः उपासने अन्तर्भावः क्रियते, भक्त उपासनस्य अन्तर्भावः न क्रियते। अतएव मया उच्यते, सर्वदा उच्यते, तत्र यत्किमपि वेदान्तदेशिकैः वा शुद्धप्रकाशिकाचार्यैः वा अन्यैः आचार्यैः उक्तं स्यात्, बहुवारं उक्तं स्यात्, सर्वं भाष्यर्थमेव। भाष्ये अविद्यमाने किमपि अन्यैः नोच्यते, परन्तु अस्माभिः ज्ञातुं न शक्यते। तैः उच्यते चेत् अनन्तरम् अस्माभिः ज्ञायते भाष्ये। उपासनपर्यायत्वात् भक्तिशब्दस्य अत एव श्रुतिस्मृतिभिः एवम् अभिधीयते। तमेव विदित्वा अतिमृत्युमेति, तमेव विद्वान् अमृतैः भवति। नान्यः पन्थः अयनाय विद्यते। नाहं वेदैः न तपसा न दानेन न चैजया। स्मृतिः शक्य एवं विधो द्रष्टुं दृष्टवानसि मां यथा। अहं वेदैः तपसा दानेन युज्यया, युज्या नाम यागः, अहं तावत् प्राप्तुम् एवं विधा द्रष्टुं न शक्यः। विश्वरूपविषये मां यथा भवान् दृष्टवान् तथा दानादिना यज्ञादिना वेदाध्ययनेन द्रष्टुं कोऽपि न शक्नोति। परन्तु कथं द्रष्टुं शक्नोति, भक्त्या तु अनन्यया शक्यः। अहमेवं विधोऽर्जुन, भक्तिः अस्ति चेत् अहं तावत् द्रष्टुं शक्यः। ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तपः। ज्ञातुं शक्यते, द्रष्टुं शक्यते, तत्त्वेन द्रष्टुं शक्यते, तत्त्वेन ज्ञातुं शक्यते, प्रवेष्टुं शक्यते, प्राप्तुं शक्यते इत्यर्थः। परन्तप इति अर्जुनस्य विशेषणं। पुरुषस्तपः पार्थ भक्त्या लभ्यः। सः परः पार्थ भक्त्या लभ्यः, अन्यप्रकारेण न लभ्यः इति भगवद्गीतायाम्। एवं रूपायाः ध्रुवानुस्मृतेः साधनानि यज्ञादिकर्माणि इति यज्ञादिश्रुतेः अश्ववत् इति अभिधास्यते। एवं रूपा ध्रुवानुस्मृतिः। अस्याः ध्रुवानुस्मृतेः साधनं किम्? अस्याः ध्रुवानुस्मृतेः साधनं किम् चेत् यज्ञादीनि कर्माणि यज्ञादिश्रुतेः अश्ववत्। यः इदं सूत्रम् उक्तम्, सर्वापेक्षा च यज्ञादिश्रुतेः अश्ववत्। यथा गमनसाधनभूतः अश्वः स्वपरिकरापेक्षः, तद्वत् यज्ञादिकर्मापेक्षा विद्या इत्येव तत्र व्याख्यानं कृतमस्ति भगवता। तत्र वेदनसाधनत्वे अश्ववती इति पदं न तत्र किं भवति, उपपादकम् अस्तु। इदानीं तद् अत्र उच्यते, तत्र विविदिषन्ति इत्यत्र यज्ञादयः विविदिषोत्पत्ताय विनियुज्यन्ते।
विविदिशन्ति श्रुत्यक्षरपर्यालोचनया इत्युक्तं श्रुत्यक्षरपर्यालोचना क्रियते चेत् विविदिषा साधनत्वेन ज्ञायते, वेदनसाधनत्वं न ज्ञायते इति तत्र उक्तं। तत्र वदति तथापि तस्यैव वेदनस्य ध्यानरूपस्य आहार अनुष्ठीयमानस्य अभ्यास आधेय अतिशयस्य अप्रयाणादवर्तमानस्य ब्रह्मप्राप्ति साधनत्वात् तदुत्पत्ते सर्वाणि आश्रमकर्माणि यावज्जीव अनुष्ठेयानि। तत्र उच्यते इदं वेदनं ध्यानरूपम् आहारः अनुष्ठीयमानं तस्य अभ्यासेन अतिशयः आधीयते। ह्यः मया ध्यानं कृतम्, अद्य ध्यानं पुनः क्रियते, श्वः क्रियते, परश्वः क्रियते, प्रतिदिनं ध्यानं अधिकीक्रियते चेत्, वर्ध्यते चेत् किं भवति? अतिशयः अपि वर्ध्यते। आप्रयाणात् तत्रापि दृष्टं सूत्रम्। आप्रयाणात् मरणपर्यन्तस्य अनुवर्तनं कर्तव्यम्। तस्यैव ब्रह्मप्राप्ति साधनत्वम् उक्तम्। तदर्थं सर्वाणि आश्रमकर्माणि यावज्जीवम् अनुष्ठेयानि। यावज्जीवं नाम यावत्पर्यन्तं भवान् जीवति तावत्पर्यन्तं नाम कोऽर्थः? अस्मिन् जन्मनि न, अनन्तरजन्मन्यपि अनुष्ठेयम् इत्यर्थः। वक्ष्यति च आप्रयाणात् तत्रापि हि दृष्टम्। आप्रयाणादिदम् अनुवर्तनीयम् तत्रापि हि तस्मिन्नपि अर्थे दृष्टम्। किं दृष्टम्? शास्त्रं वर्तते आप्रयाण तस्य तावदेव चिरं यावन्नेमोक्षि अर्थसम्पत्से। यावत्पर्यन्तं जीवनं भवति तावत्पर्यन्तं कर्तव्यमिति। अग्निहोत्रादितु तत्कार्या एव तद्दर्शनादि सूत्रम्। अग्निहोत्रादितु तत्कार्या एव। तत्कार्या इत्यत्र कर्मधारय समासः न तत्पुरुषसमासः। तच्च तत् कार्यं तत्कार्यम्। उपासनात्मक कार्यार्थमेव अग्निहोत्रादि कर्तव्यम्। तद्दर्शनात् तत्र श्रुतिः वर्तते। सहकारित्वेन च सहकारित्वमपि भवति। अयम् आशयः अग्निहोत्रादिकम् अहं प्रतिदिनम् अनुतिष्ठामि, नित्यनैमित्तिकर्माणि अहम् अनुतिष्ठाम्येव, तर्हि पुनः उपासनार्थम् अनुष्ठेयं वा? इदमेव अग्निहोत्रादिकं प्रतिदिनम् अनुष्ठीयमानं सहकार्यपि भवति। वाक्यकारः उक्तवान् ध्रुवानुस्मृतेः विवेकादिभ्यः एव निष्पत्तिमाह। वाक्यकारः साधनसप्तकम् उक्तवान्। ध्रुवानुस्मृतिर्नाम मोक्षसाधनीभूता ब्रह्मविद्या साक्षात्कार रूपा, सा कथं संभवति इति पृष्टे वाक्यकारः साधनसप्तकम् उक्तवान्। तद्भवति अत्र किञ्चित् वक्तव्यं वर्तते। पूर्वपक्षिणा किम् उक्तं? विविदिषा साधनत्वेन वेदनसाधनत्वं नास्ति इत्युक्तं। तत्र अद्वैतिनां पक्षद्वयमस्ति। भामतीकारः विविदिषा साधनत्वं वदति, विवरणकारः वेदनसाधनत्वं वदति। पक्षद्वयं तेषामपि वर्तते। अत्र भगवान् किं करोति? वेदनसाधनत्वमेव स्वीकरोति। वेदनसाधनत्वमेव स्वीकरोति। विविदिषा साधनत्वे का अनुपत्तिः वक्तव्यं किल? श्रुतप्रकाशिकायाम् उक्तं विविदिषा साधनत्वं यद्युच्यते तर्हि अन्योन्याश्रयः भवति इति। कथम् इति चेत् अन्योन्याश्रयः आत्माश्रयो वा भवति। कथम् इति चेत् प्रथमतः श्रुत्यक्षरपर्यालोचनं कुर्मः। असिना जिघंसति इति प्रयोगः वर्तते। असिना हन्तुम् इच्छति इत्यर्थः। तत्र असेः कुत्र साधनत्वम्? इच्छायां साधनत्वं वा अनने साधनत्वं वा? अनने एव साधनत्वम्। अयमेकः विषयः। न केवलं तत्, सन्नन्तप्रयोगस्थले शाब्दबोधवर्णनकाले गदाधरभट्टाचार्येण अपि धात्वर्थं प्रत्येव तत्र कारणत्वम् उक्तवान्। धात्वर्थान्वयमेव उक्तवान्। अस्तु,
तत्र असिनाजिघांसति इत्यादौ धात्वर्थान्वयः एव इष्टः इति कृत्वा तुल्यन्यायेन विविदिशन्ति इत्यत्र यज्ञादीनां वेदनसाधनत्वेन वक्तव्यम् इति स्थितिः। अन्योन्याश्रयः कथं भवति? सर्वेषां पुरुषाणाम् अवान्तर उपाये प्रवृत्तिः भवति किल, यागे प्रवृत्तिः कस्यचित् भवति। कदा? स्वर्गेच्छा भवति चेत्, स्वर्गेच्छां विना यागे प्रवृत्तिः न भवति। यागादौ प्रवृत्तिः स्वर्गादि इच्छया भवति, यागाद्यर्थं द्रव्यार्जने प्रवृत्तिर्भवति किल, द्रव्यार्जने प्रवृत्तिः यागेच्छया भवति। यागेच्छया द्रव्यार्जने प्रवृत्तिः, स्वर्गेच्छया यागे प्रवृत्तिः, इत्यत्र विपरीतनास्ति। द्रव्यार्जने प्रवृत्तिरपि स्वर्गेच्छया भवति, स्वर्गेच्छया एव द्रव्यार्जनेपि प्रवृत्तिर्भवति। तद्वत् विविदिषा साधनत्वं यागादिषु उच्यते चेत् यागानुष्ठानं विविदिषा सिद्ध्यर्थं भवति। इच्छा सिद्ध्यर्थम् अनुष्ठानम्। तत्र इच्छा सम्पाद्यं यत् वेदनम्, इच्छया तु किं भवति? वेदनं भवति। वेदने इच्छां विना यागे इच्छा न भवति। नाम वेदनेच्छा प्रथमतः, अनन्तरं वेदनेच्छा विषयक इच्छा, अनन्तरं यज्ञादिषु इच्छा। वेदनेच्छया वेदनं भवति, वेदनेच्छा तावत् यज्ञाद्यनुष्ठानेन भवति। यथा स्वर्गेच्छां विना यागाद्यर्थद्रव्यार्जनादिषु इच्छा न भवति, द्रव्यार्जनादिषु प्रवृत्तिर्न भवति। स्वर्गेच्छा नास्ति चेत् यागे प्रवृत्तिर्न भवति। यागे प्रवृत्तिर्नास्ति चेत् अयं किमर्थं द्रव्यार्जने प्रवर्तते? तद्वत् वेदनेच्छां विना विविदिषायाम् इच्छा न भवति। विविदिषायाम् इच्छा नास्ति चेत् यज्ञाद्यनुष्ठाने प्रवृत्तिर्न भवति। तर्हि किमायाति? वेदनेच्छाधीना यागादिप्रवृत्तिः, स्वर्गेच्छाधीना द्रव्यार्जने प्रवृत्तिः, वेदनेच्छाधीना यागादौ यज्ञाद्यनुष्ठाने प्रवृत्तिः। तर्हि किमायाति? अतः वेदनेच्छायां जातायां वेदन उपायभूत इच्छा सिद्ध्यर्थम् अनुष्ठानं भवति। वेदनेच्छा भवति चेदेव वेदनेच्छार्थं यज्ञाद्यनुष्ठानं, वेदनेच्छा नाम विदिशा अनुष्ठानं। तस्यां जातायां तत्र वेदनेच्छायां जातायां तदर्थम् अनुष्ठानम् अनपेक्षितम् इति तद् अनुष्ठानम् अयत्यं स्यात्। यदि वेदनेच्छा भवति चेत् यज्ञादि अनुष्ठानं भवति इत्युच्यते। तर्हि वेदनेच्छा जाता चेत् किमर्थं यज्ञादि अनुष्ठानं कर्तव्यं? वेदनेच्छायाम् असत्यां, विविदिषायाम् असत्यां यज्ञाद्यनुष्ठानं न भवति। भवता किमुच्यते? यज्ञाद्यनुष्ठानेन विविदिषा भवति इत्युच्यते। तर्हि विविदिषायां जातायां किमर्थं सः यज्ञाद्यनुष्ठानं करिष्यति? अयम् एको दोषः। अनन्तरं मया अन्योन्याश्रयः इत्युक्तं, ततः प्राक् आत्माश्रयः उच्यते टीकाकारे। वेदनेच्छा सापेक्षतया वेदनेच्छा सिद्धिः इत्युक्तौ आत्माश्रयः। वेदनेच्छा अस्ति चेदेव यज्ञाद्यनुष्ठानं, यज्ञाद्यनुष्ठाने सत्ये वेदनेच्छा इत्युक्तौ वेदनेच्छापेक्षा वेदनेच्छायाम् अस्ति आत्माश्रयः। वेदनेच्छाधीन यज्ञाद्यनुष्ठानाधीन सिद्धिगत्वं वेदनेच्छायाम् उच्यते चेत् अन्योन्याश्रयः।
वेदनेच्छया इच्छासिद्ध्यर्थं कर्मानुष्ठानम् इच्छासिद्ध्यर्थकर्मानुष्ठानात् वेदनेच्छासिद्धिः इति अन्योन्याश्रयणं भवति। अतः विविशा साधनत्वं न वक्तव्यम् इति स्थितिः। ज्ञायते वा? तत्र तु इतोपि महान् विचारः वर्तते। तत्र इदं श्रुतप्रकाशिकायाम् उक्तं परैः खण्ड्यते परैः न्याये सिद्धाञ्जनम् इत्यस्ति किल, सिद्धान्तसिद्धाञ्जनग्रन्थे अस्य खण्डनं वर्तते। तथापि तदुपरि समाधानमपि कृतं वर्तते प्रकारस्वामिभिः। यद्यपि विविदिषन्ति इत्यादयः इति ग्रन्थः अस्माभिः उपपादितः, वाक्यकारश्च साधनसप्तकम् उक्तवान् इत्युक्तं मया। तत्र साधनसप्तकं नाम किम् इति चेत् तल्लब्धिः विवेक विमोक अभ्यास क्रिया कल्याण अनवसाद अनुद्धर्षेभ्यः सम्भवात् निर्वचनाच्च इति। तल्लब्धिः उपासनलब्धिः विवेक विमोक अभ्यास क्रिया कल्याण अनवसाद अनुद्धर्षेभ्यः भवति। कथं सम्भवात् निर्वचनाच्च इति उच्यते। तत्र सम्भवो नाम उपपत्तिः, निर्वचनं नाम श्रुतिवचनम् इति। तत्र भाष्यम् अत्र अद्भुतं वर्तते, अत्र विवरणरूपं। स्वयमेव वाक्यकारः विवेकादीनां स्वरूपं च जात्याश्रयनिमित्तादुष्टादन्नात् कायशुद्धिर्विवेकः। जातिदुष्टम् आश्रयदुष्टं निमित्तदुष्टम् अन्नमस्ति किल, तत् अन्नं परिहर्तव्यम्। तादृशनिमित्तेन तादृशकारणैः अदुष्टं यद् अन्नम् अस्ति तेन कायस्य शुद्धिः भवति। अयमेव विवेकः इत्युच्यते। तत्र पश्यतु, जातिदुष्टं कळञ्जादिः जातिदुष्टं, जात्या दुष्टानि कळञ्जादीनि। आश्रयदुष्टं तत्र द्रव्यस्वामी पुरुषः। इदानीं कुत्रचित् मांसविक्रयणं भवति, तत्रैव पार्श्वे तत्र कूष्माण्डविक्रयणं भवति मयसा, तत् आश्रयदुष्टं, तत् अस्माभिः न स्वीकर्तव्यं। निमित्तदुष्टं भवति। निमित्तदुष्टं किं भवति, तत्र अस्माभिः यथावत् श्रद्धया पाककृतः अन्नं च सम्पादितं, परन्तु भगवते निवेदितमपि अज्ञात्वात् अज्ञानेन किं जातं, भोजनकाले कश्चित् केशः तत्र लब्धः, तद् अन्नं तु न भोक्तव्यम्। इदानीन्तनकाले किं क्रियते, तस्य तं केशं उपरि निष्कास्य तत्र भगवत्तीर्थमस्ति किल, तीर्थं स्वीकृत्य तीर्थेन प्रोक्ष्य अनन्तरं तत्र अन्नं स्वीकुर्वन्ति, परन्तु वस्तुतः न स्वीकर्तव्यम्। जात्याश्रयनिमित्त अदुष्टादन्नात् कायशुद्धिर्विवेकः। निर्वचनम् आहारशुद्धौ सत्त्वशुद्धिः, सत्त्वशुद्धौ ध्रुवा स्मृतिः। सत्त्वं नाम मनः। आहारः शुद्धः भवति चेत् मनः शुद्धं भवति। विवेकः काम अनभिष्वङ्गः। विवेको नाम कः, काम अनभिष्वङ्गः। काम अनभिष्वङ्गो नाम तत्र कामसम्बन्धः न स्यात्। शान्तः उपासीत। मया उक्तं शान्तशब्दस्य अर्थः ऊर्मिषट्करहिता इति। तत्र किं भवति, मोहादि ऊर्मिषट्कं किमुक्तं, तत्र ऊर्मिषट्कं मया उक्तम्। ऊर्मिषट्कं किमुक्तं, जरा मृत्यु अशनायापिपासे शोकमोहो ऊर्मिषट्कमिति। अशनायापिपासे शोकमोहो जरा मृत्यु ऊर्मिषट्कम्। ऊर्मिषट्करहितः उपासीत। तत्र तु कामशब्देन मोहः अपि अस्ति। सर्वं तु त्यक्तव्यम्। अभ्यासो नाम आरम्भणसंशीलनं पुनः पुनः।
अभ्यासः इति तत्र विषयम् अभुक्त्वा स्थातुं न शक्नोति येन विकारेण सः विकारः अभिष्वङ्गः इदानीं कश्चित् वर्तते तेन तत्र किं भवति अत्यन्तं स्वादुपदार्थः वर्तते मया स्वादुपदार्थं तं पदार्थम् अभुक्त्वा स्थातुं न शक्यते तादृशस्थितिः एव अभिष्वङ्गः गृहे भगवते निवेदितं वर्तते भगवते शक्रपोङ्गल् निवेदितं चेत् तत् भगवतः तु निवेदितुं शक्यते परन्तु अस्माकं तु शरीरे क्लेशः अस्ति चेत् अस्माभिः न स्वीकार्यते परन्तु तद् विना स्थातुं न शक्यते चेत् स एव अभिष्वङ्गः इति चेत् अनभिष्वङ्गः अपेक्षितः अत्र शान्तशब्देन रागद्वेषाद्यभावः विवक्षितः इति वदति टीका आरम्भणसंशीलनं पुनः पुनः अभ्यासः इति आरम्भण मया पूर्वं आलम्बनक्षयः शुभाश्रयः शुभशब्दस्य हे प्रत्यनीक इत्यर्थः हे प्रत्यनीकं स्वरूपं भगवतो रङ्गनाथस्य स्वरूपं श्रीनिवासस्य स्वरूपं वरदराजस्य स्वरूपं हे प्रत्यनीकं यत् स्वरूपमस्ति तस्य स्वरूपस्य पुनः संशीलनं स्मरणं क्रियते किल अभ्यासः इत्युच्यते निर्वचनं च स्मार्तमुदाहृतं भाष्यकारेण भाष्यकारः कः द्रविडभाष्यकारः भगवता भाष्यकारशब्देन सर्वदा स एव उच्यते सदा तद्भावभावितः गीतायां सदा तद्भावभावितः तद्विषयकस्मरणेनैव विशिष्टः वर्तते क्रिया इत्यस्य अनन्तरं पञ्चमहायज्ञाद्यनुष्ठानं शक्तितत्क्रिया पञ्चमहायज्ञाद्यनुष्ठानं शक्तिता यथाशक्ति कर्तव्यम् तत्र निर्वचनं वर्तते क्रियावानेष ब्रह्मविदां वनिष्ठः पश्यन्तु अग्निहोत्रादिकं ब्रह्मविद्यायाम् अङ्गम् इत्यत्र श्रुतिः मुण्डकोपनिषत् श्रुतिरेव प्रमाणम् क्रियावान् एषः ब्रह्मविविदुषूणां वरिष्ठः इति नोक्तं ब्रह्मविदां वरिष्ठः इत्युक्तम् तत्र वेदने क्रियायाः अङ्गत्वं साक्षात् श्रुतिः वदति क्रियावान् ब्रह्मविदां वरिष्ठः क्रियावान् ब्रह्मविदां वरिष्ठः इत्युक्तौ ब्रह्मविद्वगत उत्कर्षः क्रियावत्तो प्रयुक्तः उद्देश्यतावच्छेदकविधेयोः असदिबाधके प्रयोज्यप्रयोजकभावः वर्तते तमेतं वेदानुवचनेन ब्राह्मणा विदुषन्ति यज्ञेन दानेन तपसा अनाशकेन इति श्रुतिः अपि अस्ति सत्य आर्जव दया दान अहिंसा अनविद्या कल्याणानि कल्याणं नाम सत्यं नाम भूतहितं सत्यं नाम इदानीं नाटकं वद इत्यादिषु उच्यते तत्र सत्यं भूतहितं सत्यं भूतहितम् आर्जवं मनोवाक्कायानाम् ऐकरूप्यं मनोवाक्कायानाम् एकरूपता आर्जवं भवति यद्धि मनसा ध्यायति तद्वाचा वदति तत्कर्मणा करोति वेदान्तदेशिके उक्तं करणत्रयसारूप्यम् इति सौख्यरसायनम् तदेव अत्र आर्जवशब्देन उच्यते दया स्वार्थनिरपेक्षा निरपेक्षं परदुःख असहिष्णुत्वं दया नाम स्वार्थनिरपेक्षं परदुःख असहिष्णुत्वम् अस्माकमपि कदाचित् भवति तत्र किञ्चित् स्वार्थं भवेत् कदाचित् सः बहु कष्टमनुभवति इति अस्माभिः तस्य दुःखम् अस्माभिः न शक्यते परन्तु कदाचित् स्वार्थं भवेत् स्वार्थं विना स्वार्थनिरपेक्षं परदुःख असहिष्णुत्वं दया अहिंसा नाम करणत्रयेणापि परपीडानिवृत्तिः अहिंसा नाम मया हस्तेन कस्यापि ताडनं न कृतं भो तथा नास्ति मनसापि परस्य अहितं न चिन्तनीयं परपीडा न चिन्तनीया दानं नाम लोभराहित्यम् अविद्या परकीये स्वत्वबुद्धिः अनविद्या नाम तदभावः परकीयवस्तूनि स्वत्वबुद्धिः इदानीं परकीयं वस्तु सर्वकारस्य वस्तु अस्ति स्वकीयत्वबुद्धिः न कर्तव्या
इदं सर्वं कल्याणशब्देन उच्यते। निर्वचनं सत्येन लभ्यः मुण्डकोपनिषदि वर्तते। तद् सत्यशब्दस्य अर्थः भूतहितम् इति भाष्यकारेण उक्तमस्ति। सर्वम् अस्माभिः ज्ञातम्। यतः अत्र एवम् उक्तमस्ति। मुण्डकोपनिषद्व्याख्यानं भाष्यकारेण तथा विशिष्य न कृतं। मुण्डकोपनिषदः सङ्ग्रहः भाष्यकारेण कृतः अदुश्चत्वाधिकरणे। एकैकपदस्य अर्थवर्णनं न कृतं। तत्र सत्यशब्दार्थः भूतहितपरः भूतहितम् इति तु अत्रैव उक्तमस्ति। एतद् मनसि धर्तव्यमस्ति। तेषामेष विरजो ब्रह्मलोकः इति अस्ति। तेषामेष ये तावत् सत्याद्यनुष्ठानं कुर्वन्ति तेषामेव विरजो ब्रह्मलोकः। विरजः नाम श्रीवैकुण्ठक्षेत्रम्। देशकालवैगुण्या शोकवस्त्वाद्य अनुस्मृतेश्च तज्जं दैन्यम् अभास्वरत्वं मनसोऽवसादः इति। देशकालवैगुण्यात् पश्यन्तु, देशवैगुण्यं कालवैगुण्यं भवति। तत्र शोकवस्त्वादि अनुस्मृतेश्च तज्जं दैन्यम् अभास्वरत्वं मनसः अवसादः। एवं भवति। अस्माकं देशवैगुण्यं भवति, कालवैगुण्यं भवति। काले किञ्चित् क्लेशः। शोकवस्त्वादि अनुस्मरणं क्रियते किल। मया उक्तं किल इतः प्राक् शोकहेतुभूतवस्तूनां स्मरणेन किञ्चित् दैन्यं भवति, दीनता भवति। तद् अभास्वरत्वं नाम अप्रकाशः। तत्र अभास्वरत्वमेव दैन्यम्। अभास्वरत्वविशिष्टदैन्यमिति नार्थः। अभास्वरत्वरूपं यद् दैन्यं तदेव अवसादः। तद्विपर्ययः अनवसादः इति निर्वचनं। नायमात्मा बलहीनेन लभ्यः। वदति नायमात्मा बलहीनेन लभ्यः। बलहीनेन अयमात्मा लब्धुं न शक्यते। तत्र बलहीनेन इत्यस्य विवरणं भाष्ये, गीताभाष्ये शान्ते मनसि आत्मध्यानं सम्पत्स्यते इत्युक्तं भगवता। अत्यन्तं दुःखी भवति, तस्य कथम् आत्मध्यानं भवति? शान्ते मनसि दुःखं नास्ति चेत् प्रसन्नचित्तः इति भवति। तद्विपर्ययेज तुष्टिः उद्धर्षः। तद्विपर्ययेण जायमाना तुष्टिः उद्धर्षः। तद्विपर्ययः अनुद्धर्षः। अतिसन्तोषस्य विरोधी इत्यर्थः। तत्र अतिसन्तोषोऽपि विरोधः। तत्र अनवसाद अनुद्धर्षेभ्यः। उद्धर्षो नाम सन्तोषः। अतिसन्तोषोऽपि न कर्तव्यः। तत्र अस्माकम् आचार्याः यथा आसन् तथैव तेषां सन्तोषोऽपि नास्ति, दुःखमपि नास्ति। आचार्यपादाः तथैव आसन्। तथैव तत्र स्थितप्रज्ञः इति उच्यते खलु। सर्वं भगवदायत्तम्। यत्किञ्चित् भगवता अस्माकं सन्तोषकारणं किञ्चित् दत्तं चेत् ईषत् सन्तोषः कर्तव्यः। तदर्थं किल भगवता दत्तं। भगवता तत्र इदानीं भगवता अनुग्रहेण भगवद्दर्शनं जातमिति वदितं। तत्र मया सन्तोषः न प्राप्यते इति कथं? सन्तोषार्थं किल भगवता सा उपायः कल्पितः इति। एवं नियमयुक्तस्य कर्मानुष्ठानेनैव विद्यानिष्पत्तिरित्युक्तं भवति। तथा च कृष्णन्तरं यथा